श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अथ एकोनविंशोऽध्यायः 19வது அத்தியாயம் பிருத்து 100 அஸ்வமேத வேள்விகள் செய்தல். மைத்ரேய உவாச்ச அதா தீக்ஷத ராஜா தூ ஹயமேதசதேன சஹ ब्रह्मा वर्ते मनोक्षेत्रे यत्र प्राची सरस्वती तदभिप्रेत्य भगवान् कर्मातिशयमात्मनः शतक्रतुर्नममृषे पृतोर्यज्ञमहोत्सवं यत्र यज्ञपतिः साक्षात् भगवान् हरिरीश्वरः अन्वभूयत सर्वात्मा सर्वलोकगुरुप्रभुः अन्वितो ब्रह्म सर्वाभ्यां लोकपालैः सहानुगैः उपगीयमानो गन्धर्वैर्मुनिभिश्चाप्सरो गणैः सिद्धा विद्याधरा दैत्या दानवा गुह्यकादयः सुनन्दनन्दप्रमुखाः पार्षदप्रवरा हरेः कपिलो नारदो दत्तो योगेशासनकादयः तमन्वीयुर्भागवता ये च तत्सेवनोत्सुकाः यत्र धर्मदुग्धा भूमिः सर्वकामदुग्धा सति दोग्धिस्माभीप्सितान् अर्थान् यजमानस्य भारत ऊहुः सर्वरसान् नद्यः क्षीरदत्यन्नगोरसान् तरवो भूरिवर्ष्मानः प्रासूयन्तमदुच्युतः सिन्धवो रत्ननिकरान् गिरयोन्नं चतुर्विधम् उपायनम् उपाजह्रुः सर्वे लोकासपालकाः इति चादोक्षजे सस्य पृतोस्तु परमोदयम् असूयन् भगवान् इन्द्रः प्रतिघातमचीकरत् चरमेनाश्वमेधेन यजमाने यजुष्पतिं वैन्ये यज्ञपशुं स्पर्धन् अपोवाहतिरोहितः तमत्रिर्भगवान् ऐक्षत्वरमानं विहाय सा आमुक्तमिव पाखण्डं यो धर्मे धर्मविभ्रमः अत्रिनाचोदितो हन्तुं पृथुपुत्रो महारथः अन्वधावत संक्रुद्धस्तिष्ठतिष्ठेति चाब्रवीत् तं तादृशाकृतिं वीक्ष्य मेने धर्मं शरीरिणं जटिलं भस्मनाच्छन्नं तस्मै बाणं न मुञ्चति वदान्निवृत्तं तं भूयो हन्तवेत्रिरचोदयत् जहि यज्ञहनं तात महेन्द्रं विबुधाधमम् एवं वैन्यसुतप्रोक्तस्त्वरमानं विहाय सा अन्वद्रवत् अभिक्रुद्धो रावणं कृद्रराडिव पुष्पं रूपं च तद्दित्वा तस्मा अन्तर्हितस्वराट् वीरस्वपशुमादाय पितुर्यज्ञमुपेयिवान् तत्तस्य चाद्भुतं कर्म विचक्ष्य परमर्षयः नामधेयं तदुस्तस्मै विजिताश्व इति प्रभो उपसृज्य तमस्तीव्रं जहाराश्वं पुनर्हरिः चशालयूपतश्चन्नो हिरण्यरशनं विभुः अत्रिः सन्दर्शयामास त्वरमानं विहाय सा कपालकट्वाङ्गधरं वीरो नैनमपाधत अत्रिनाचोदितस्तस्मै सन्दधे विशिखं वृषा शोष्वं रूपं च तद्धित्वा तस्तावन्तर्हितस्वराट् वीरश्चाश्वमुपादाय पितृयज्ञमथाव्रजत् तदवध्यं हरेरूपं जगृहुर्ज्ञानदुर्बलाः यानि रूपाणि जगृहे इन्द्रो हयजिहीर्षया तानि पापस्य खण्डानि लिङ्गं खण्डमिहोच्यते एवमिन्द्रे हरत्यश्वं वैन्ययज्ञजिगांसया
तद्गृहीतविसृष्टेषु पाखण्डेषु मतिर्नृणां धर्म इत्युपधर्मेषु नग्नरक्तपटादिषु प्रायेण सज्जते भ्रान्त्या पेशलेषु च वाग्मिषु तत विज्ञाय भगवान् पृथुपराक्रमः इन्द्राय कुपितो बाणम् आदद्धोऽत्यतकार्मुकः तमृद्विजशक्रवधाभिसन्धितं विचक्ष्य दुष्प्रेक्ष्यमसह्यरंहसं निवारयामासुरहो महामते न युज्यते त्राण्यवदः प्रचोदितात् वयं मरुत्वन्तमिहार्तनाशनं ह्वयामहे त्वच्छ्रवसाः तत्विषम् अयातयामोपहवैरनन्तरं प्रसह्य राजन् जुहवामते हितम् इत्यामन्त्र्य क्रतुपतिं विदुरास्यत्विजोरुषा सृगस्ताञ्जुह्वतोऽभ्येत्य स्वयंभुः प्रत्यशेषध नवध्यो भवतामिन्द्रो यद्यज्ञो भगवत्तनुः यं जिगांसत यज्ञेन यस्येष्टास्तनवः तदितं पश्यत महद्धर्मव्यतिकरं द्विजाः इन्द्रेणानुष्ठितं राज्ञः कर्मैतद्विजिघांसता पृथुकीर्ते पृथोर्भूयात् तर्ह्येको न शतक्रतुः अलं ते क्रतुभिस्विष्टैर्यद्भवान् मोक्षधर्मवित् नैवात्मने महेन्द्राय रोषमाहर्तुमर्हसि उभावपि हि भद्रं ते उत्तमश्लोकविग्रहौ मास्मिन् महाराज कृता स्म चिन्ताम् निशामयास्मद्वच आदृतात्मा यध्यायतो दैवहतं नु कर्तुं मनोतिरुष्टं विशते तमोन्धम् क्रतुर्विरमतामेष देवेषु दुरवग्रहः धर्मव्यतिकरो यत्र पाकण्ठैरिन्द्रनिर्मितैः देवीरिन्द्रोपसंसृष्टैः पाकण्ठैर्हारिभिर्जनम् क्रियमाणं विचक्ष्वैनं यस्ते यज्ञदृगश्वमुट् भवान् परित्रातुमिहावतीर्णो धर्मं जनानां समयानुरूपं वेनापचारादवलुप्तमध्य तद्देहतो विष्णुकलासि वैन्य सत्वं विमृश्यास्य भवं प्रजापते सङ्कल्पनं विश्वसृजां पिप्रुहि ऐन्द्रीं क्षमायामुपधर्ममातरं प्रचण्डपाकण्ठपतं प्रभोजहि मैत्रेय उवाच इत्थं स लोकगुरुणा समादिष्टो विशाम्पतिः तथा च कृत्वा वात्सल्यं मघोनापि च सन्धते कृत्वा बभृतस्नानाय पृथवे भूरि कर्मणे वरान्ददुस्ते वरदा एतद्बर्हिषि तर्पिताः विप्रा सत्याशिषस्तुष्टाः श्रद्धया लब्धदक्षिणाः आशिषो युयुजुः क्षक्तरादिराजाय सत्कृताः त्वया हूता महाबाहो सर्व एव समागताः पूजिता धानमानाभ्यां पितृदेवर्षि मानवाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुविजये नाम 19विंशोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।